श्रीगुरुभ्यो नमः श्रीललिता अष्टोत्तरसतनामावली ॐ शिवायै नमः ॐ भवान्यै नमः ॐ कल्याण्यै नमः ॐ गौर्यै नमः ॐ काल्यै नमः ॐ शिवप्रियायै नमः ॐ कात्यायन्यै नमः ॐ महादेव्यै नमः ॐ दुर्गायै नमः ॐ आर्यायै नमः ॐ चण्डिकायै नमः ॐ भवान्यै नमः ॐ चन्द्रचूडायै नमः ॐ चन्द्रमुख्यै नमः ॐ चन्द्रमण्डलवासिन्यै नमः ॐ चन्द्रहासकरायै नमः ॐ चन्द्रहासिन्यै नमः ॐ चन्द्रकोटिभायै नमः ॐ चिद्रूपाय नमः ॐ चित्कलायै नमः ॐ नित्यायै नमः ॐ निर्मलायै नमः ॐ निष्कलायै नमः ॐ कलायै नमः ॐ भव्यायै नमः ॐ भवप्रियायै नमः ॐ भव्यरूपिण्यै नमः ॐ कलभाषिण्यै नमः ॐ कविप्रियायै नमः ॐ कामकलायै नमः ॐ कामदायै नमः ॐ कामरूपिण्यै नमः ॐ कारुण्यसागराय नमः ॐ काल्यै नमः ॐ संसारार्णवतारकायै नमः ॐ दूर्वाभायै नमः ॐ दुष्टभयदायै नमः ॐ दुर्जयायै नमः ॐ दुरितापहायै नमः ॐ ललितायै नमः ॐ राजदायै नमः ॐ सिद्धायै नमः ॐ सिद्धेस्यै नमः ॐ सिद्धिदायिन्यै नमः ॐ शर्मदायै नमः ॐ शान्त्यै नमः ॐ अव्यक्तायै नमः ॐ शङ्खकुण्डलमण्डितायै नमः ॐ शारदायै नमः ॐ शङ्कर्यै नमः ॐ साध्यै नमः ॐ श्यामलायै नमः ॐ कोमलाकृत्यै नमः ॐ पुष्पिण्यै नमः ॐ पुष्पबाणाम्बायै नमः ॐ कमलायै नमः ॐ कमलासनायै नमः ॐ पञ्चबाणस्तुतायै नमः ॐ पञ्चवर्णरूपाय नमः ॐ सरस्वत्यै नमः ॐ पञ्चम्यै नमः ॐ परमायै नमः ॐ लक्ष्मी नमः ॐ पावन्यै नमः ॐ पापहारिण्यै नमः ॐ सर्वज्ञायै नमः ॐ वृषभारूढायै नमः ॐ सर्वलोकवशङ्कर्यै नमः ॐ सर्वस्वतन्त्राय नमः ॐ सर्वेस्यै नमः ॐ मङ्गलकारिण्यै नमः ॐ निरवद्यायै नमः ॐ नीरदाभायै नमः ॐ निर्मलायै नमः ॐ निश्चयात्मिकायै नमः ॐ निर्मदायै नमः ॐ नियताचारायै नमः ॐ निष्कामायै नमः ॐ निगमालयायै नमः ॐ नादिबोधायै नमः ॐ ब्रह्माण्यै नमः ॐ कौमार्यै नमः ॐ गुरुरूपिण्यै नमः ॐ वैष्णव्यै नमः ॐ समयाचारायै नमः ॐ कौलिन्यै नमः ॐ कुलदेवतायै नमः ॐ सामगानप्रियायै नमः ॐ सर्ववेदरूपायै नमः ॐ सरस्वत्यै नमः ॐ अन्तर्यागप्रियायै नमः ॐ आनन्दायै नमः ॐ बहिर्यागपरार्चितायै नमः ॐ वीणागानरन्दाय नमः ॐ अर्धोन्मीलितलोचनायै नमः ॐ दिव्यचन्दनदिग्धाङ्ग्यै नमः ॐ सर्वसाम्राज्यरूपिण्यै नमः ॐ तरङ्गीकृतस्वापाङ्गवीक्षारक्षितसज्जनायै नमः ॐ सुधापानसमुद्वेलहेलामोहितधूर्जटयै नमः ॐ मतङ्गमुनिसम्पूज्यायै नमः ॐ मतङ्गकुलभूषणायै नमः ॐ मकुटाङ्गदमञ्जीरमेखलादामभूषितायै नमः ॐ वूर्मिकाकिङ्किणीरत्नकङ्कणादिपरिष्कृतायै नमः ॐ मल्लिका मल्लिकामालतीकुन्दमन्दाराञ्चितमस्तकायै नमः ॐ ताम्बूलकवलोदञ्चत्कपोलतलसोभिन्यै नमः ॐ त्रिमूर्तिरूपायै नमः ॐ त्रैलोक्यसुमोहनतनुप्रभायै नमः